नैष्कर्म्यसिद्धौ द्वितीयेऽध्याये 52तमः श्लोकः। तत्र सम्बन्धः वस्तुयाथात्म्यानवबोधपटलावनद्धाक्षः सन् शुभ्रूः सुनासा सुमुखी सुनेत्रा चारुहासिनी कल्पनामात्रसम्मोहात् रामेत्यालिङ्गते शुचिम्। अज्ञानम् अशुचौ अपि शोभनत्वभ्रान्तिं जनयति इत्येतदिदानीमुच्यते। वस्तुयाथात्म्य अनवबोधपटल अवनद्धाक्षः सन्। वस्तुयाथात्म्य अनवबोधः इत्युक्ते वस्तुनः आत्मनः स्वरूपस्य अज्ञानं, स्वरूपविषयकम् अज्ञानं, तदज्ञानम् एव पटः इव भवति। वस्तुयाथात्म्य अनवबोधः एव पटलः इव भवति इत्युक्ते पटः इव भवति। तेन पटेन अवनद्धाक्षः इत्युक्ते तस्य कस्यचित् नेत्रे आवृते वर्ततः। अज्ञानान्धकारे अज्ञानरूपेण पटेन कस्यचिन्नेत्रे आवृते स्तः। तादृशः सन् सः किं करोति इति चेत् अशुचौ कस्मिंश्चित् स्त्रीशरीरे शोभनत्वभ्रान्तिं करोति। तदेव उच्यते कल्पनामात्रसम्मोहात्। कल्पनया व्यामोहितः सन् शुभ्रूः इत्युक्ते शोभनौ भ्रुवौ यस्याः सा शुभ्रूः। कस्याश्चित् शरीरं शुभ्रूः वर्तते, मुखं शुभ्रूः वर्तते, सुनासा नासा शोभना वर्तते, नासिका शोभना वर्तते, सुमुखी मुखं सुन्दरं वर्तते, सुनेत्रा नेत्रे सुन्दरे स्तः, चारुहासिनी तस्याः हसनं सुन्दरं वर्तते, रामा इत्युक्ते काचित् शोभना रमणीया स्त्री इति अशुचिम् आलिङ्गते। अशुचिं स्त्रीशरीरं कश्चन आलिङ्गते। इयं स्त्री शोभना वर्तते, अत्यर्थं मनोहरा वर्तते इति। अज्ञानेन अशुचौ शोभनत्वभ्रान्तिः सञ्जाता तस्य। अत्र व्याख्यानं पठ्यते चन्द्रिकायां। कल्पनायाः अयथावस्तुव्यवहारहेतुत्वे दृष्टान्तान्तरम् आह। कल्पना एव अयथावस्तुव्यवहारं जनयति। कल्पनया अयथावस्तुव्यवहारो भवति इत्युक्ते मिथ्याभूते वस्तुनि व्यवहारो भवति।
इत्येतत्र इत्यत्र दृष्टान्तः प्रदर्श्यते। पूर्वमेव कश्चन दृष्टान्तः प्रदर्शितः आसीत्, सोमशर्मपिता इति। इदानीं दृष्टान्तान्तरं प्रदर्श्यते। शुभ्रूसुनासा सुमुखीति वस्तुयाथात्मेति। वस्तुयाथात्मेति इति मूले वर्तते। तत्र श्लोकः स्पष्टार्थो वर्तते, तस्मान्न व्याख्यातम् आधिक्येन। अग्रिमस्य श्लोकस्य सम्बन्धः सर्वस्य अनर्थजातस्य जिहासितस्य मूलम् अहङ्कार एव। तस्य आत्मानात्मोपरागात् सर्वं यदनर्थजातं वर्तते, संसारानर्थजातं, तज्जिहासितं वर्तते। मुमुक्षुणा तु जिहासितमेवास्ति। तत् जिहासितम् इत्युक्ते हातुम् इष्टं जिहासितम् इति, त्यक्तुमिष्टं। मुमुक्षुणा मुमुक्षोः संसारः त्यक्तव्यः इति बुद्धिर्जायते। तस्मात् संसारानर्थजातः जिहासितो वर्तते, त्यक्तुमिष्टो वर्तते। तादृशस्य अनर्थजातस्य मूलम् अहङ्कारो भवति। संसारानर्थजातस्य मूलम् अहङ्कारो वर्तते। अत्र अहङ्कारः इत्युक्ते अंतःकरणम् एव। अंतःकरणं यत्र अहम् इत्यभिमानो जायते, तादृशम् अंतःकरणम् अहं वृत्तेः आश्रयभूतम् अंतःकरणम् अहङ्कारः इत्युच्यते। तत्र अहङ्कारः एव तस्य मूलं कथं भवति इति चेत्, तस्य आत्मानात्म उपरागात्। अयम् अहङ्कारः एव आत्मानात्मनोरुभयोरपि उभाभ्यामपि, आत्मानात्मभ्याम् उभाभ्यामपि सह अस्य अहङ्कारस्य उपरागो भवति, सम्बन्धो भवति। इत्युक्ते आत्मना सह अनात्मनोः यः सम्बन्धो वर्तते, तत् अहङ्कारे एव भवति, सः सम्बन्धः। आत्मानात्मनोः सम्बन्धः अहङ्कारेणैव क्रियते। तदेवोक्तम् आत्मानात्म उपरागादिति। उभयोरपि सम्बन्धः तत्र वर्तते अहङ्कारे। अहङ्कारः नास्ति चेत् अनात्मभिः सह अस्माकं कोऽपि सम्बन्धः एव न स्यात्। संसारेण सह, संसारानर्थजातेन सह अस्माकं कोऽपि सम्बन्धः एव न स्यात्। तत्र एवं तदवगन्तव्यं, सुषुप्तौ अहङ्कारः नास्ति, आत्मा अस्ति, अहङ्कारः नास्ति। तस्मात् अनात्मभिः सह अस्माकं सम्बन्धोऽपि नास्ति तत्र सुषुप्तौ। जाग्रति वा स्वप्ने वा अहङ्कारो वर्तते, तदा अस्माकम् अनात्मसम्बन्धो जायते। अहङ्कारसत्त्वे अनात्मसम्बन्धसत्त्वम्,
ಅಹಂಕಾರಾಭಾವೇ ಅನಾತ್ಮಸಂಬಂಧಾಭಾವಃ ತಸ್ಮಾತ್ ಅಹಂಕಾರಃ ಏವ ಆತ್ಮಾನಾತ್ಮನೋಃ ಸಂಬಂಧಂ ಜನಯತಿ ಇತಿ. ತತ್ಕಥಂ ಇತ್ಯೇತದುಚ್ಯತೆ ಅಗ್ರೆ ಶ್ಲೋಕೇನ ಉಚ್ಯತೆ. ಅತ್ರ ನ ತು ಪರಮಾರ್ಥತಃ ಆತ್ಮನಃ ಅವಿದ್ಯಯಾ ತತ್ಕಾರ್ಯೇಣ ವಾ ಸಂಬಂಧಃ ಅಭೂತ್ ಅಸ್ತಿ ಭವಿಷ್ಯತಿ ವಾ. ಪರಮಾರ್ಥತಃ ವಸ್ತುಗತ್ಯ ಆತ್ಮನಃ ಅವಿದ್ಯಯಾ ತತ್ಕಾರ್ಯೇಣ ವಾ ಸಂಬಂಧಃ ಪೂರ್ವಮಪಿ ನ ಅಭೂತ್. ಇತಃ ಪೂರ್ವಂ ಅಪಿ ಕದಾಚಿತ್ ಆತ್ಮನಃ ಸಂಬಂಧಃ ನಾಸೀತ್. ಅಸ್ತಿ ವಾ ಇದಾನೀಮಪಿ ವರ್ತಮಾನೇಪಿ ನಾಸ್ತಿ. ಭವಿಷ್ಯತಿ ವಾ ನ ಭವಿಷ್ಯತ್ಯಪಿ. ಸಂಬಂಧಃ ಅಗ್ರೇಪಿ ನ ಭವಿಷ್ಯತಿ. ಆಗಾಮಿನಿ ಕಾಲೇಪಿ ನ ಭವಿಷ್ಯತಿ ಸಂಬಂಧಃ. ತಸ್ಯ ಅಪರಿಲುಪ್ತದೃಷ್ಟಿಸ್ವಾಭಾವ್ಯಾತ್. ಕುತಃ ಆತ್ಮನಃ ಅನಾತ್ಮಭಿಃ ಸಹ ಸಂಬಂಧೋ ನ ಭವತಿ ಇತಿ ಚೇತ್ ತಸ್ಯ ಅಪರಿಲುಪ್ತದೃಷ್ಟಿಸ್ವಾಭಾವ್ಯಾತ್. ಆತ್ಮನಃ ಸ್ವಭಾವಃ ಏವ ಅಪರಿಲುಪ್ತದೃಷ್ಟಿಸ್ವಭಾವಃ. ಇತ್ಯುಕ್ತೆ ಕೂಟಸ್ಥಚೈತನ್ಯಂ ಆತ್ಮನಃ ಸ್ವಭಾವಃ. ನಿತ್ಯಚೈತನ್ಯರೂಪಃ ಆತ್ಮ. ತಸ್ಯ ಬೋಧೈಕರೂಪಸ್ಯ ಚೈತನ್ಯೈಕರೂಪಸ್ಯ ಆತ್ಮನಃ ಜಡೈಃ ಅನಾತ್ಮಭಿಃ ಸಹ ಸಂಬಂಧಃ ಕದಾಚಿನ್ನ ಭವಿತುಮರ್ಹತಿ. ಯಥಾ ಪ್ರಕಾಶಕಸ್ಯ ಸವಿತುಃ ಸಂಬಂಧಃ ಪ್ರಕಾಶ್ಯಮಾನೇನ ಜಗತಾ ಸಹ ಕದಾಚಿನ್ನ ಭವತಿ. ಪ್ರಕಾಶ್ಯಮಾನೇನ ವಿಷಯೇಣ ಸಹ ತಸ್ಯ ಸಂಬಂಧಃ ಕದಾಚಿನ್ನ ಭವತಿ. ತಥೈವ ಅವಿಪರಿಣಾಮಿನಃ ಚೈತನ್ಯಸ್ಯ ಸಂಬಂಧಃ ಅನಾತ್ಮಭಿಃ ಸಹ ಕದಾಚಿನ್ನ ಭವತಿ. ಜಡೈರನಾತ್ಮಭಿಃ ಸಹ ನ ಕದಾಚಿತ್ ಕ್ವಚಿತ್ ದೃಶ್ಯತೆ ನ ಭವಿತುಮರ್ಹತ್ಯಪಿ. ಇದಾನೀಂ ಶ್ಲೋಕೆ ಅಹಂಕಾರಸ್ಯ ಆತ್ಮಾನಾತ್ಮ ಉಪರಾಗಃ ಕಥಂ ಇತ್ಯೇತತ್ ಪ್ರದರ್ಶ್ಯತೆ. ದೃಶ್ಯಾನುರಕ್ತಂ ತದ್ದೃಷ್ಟೃ ದೃಶ್ಯಂ ದ್ರಷ್ಟ್ರನುರಂಜಿತಂ ಅಹಂ ವೃತ್ಯೋಭಯಂ ರಕ್ತಂ ತನ್ನಾಶೇದ್ವೈತತಾತ್ಮನಃ ಇತಿ. ತತ್ರ ಅನ್ವಯಃ ತದ್ ಇತ್ಯುಕ್ತೆ ಅಂತಃಕರಣಂ. ತದ್ ಅಂತಃಕರಣಂ ದೃಶ್ಯಾನುರಕ್ತಂ ಸತ್ ದ್ರಷ್ಟೃಭವತಿ ವಿರಾಮಃ. ದ್ರಷ್ಟೃನುರಂಜಿತಂ ಇತ್ಯುಕ್ತೆ ಚೈತನ್ಯಾನುರಂಜಿತಂ ಸತ್ ಆತ್ಮನಃ ದೃಶ್ಯಂ ಭವತಿ ವಿರಾಮಃ. ದ್ರಷ್ಟೃನುರಂಜಿತಂ ಇತ್ಯುಕ್ತೆ ಚೈತನ್ಯಾನುರಂಜಿತಂ ಸತ್ ಆತ್ಮನಃ ದೃಶ್ಯಂ ಭವತಿ ವಿರಾಮಃ. ಏವಂ ಅಹಂ ವೃತ್ಯಾ ಉಭಯಂ ರಕ್ತಂ ವಿರಾಮಃ. ಇತ್ತಂ ಅಹಂಕಾರಃ ಆತ್ಮನಾ ಸಹ ಅನಾತ್ಮನಾ ಸಹ ಚ ಸಂಬದ್ಧೋ ವರ್ತತೆ. ಅತಃ ತನ್ನಾಶೆ ಇತ್ಯುಕ್ತೆ ಅಹಂಕಾರನಾಶೆ ಆತ್ಮನಃ ಅದ್ವೈತತಾ ಸಿದ್ಧ್ಯತಿ. ಅತಃ ತಸ್ಮಾತ್ ತನ್ನಾಶೆ ಇತ್ಯುಕ್ತೆ ಅಹಂಕಾರನಾಶೆ
ಆತ್ಮನಃ ಅದ್ವೈತತಾ ಸಿದ್ಧ್ಯತಿ. ವಿರಾಮಃ. ಅತ್ರ ವ್ಯಾಖ್ಯಾನಂ. ಯದುಕ್ತಂ ಅಹಂ ತದುಭಯಂ ಬಿಭ್ರತ್ ಭ್ರಾಂತಿಮಾತ್ಮನಿ ಯಚ್ಛತಿ ಇತಿ ತತ್ ಪ್ರಪಂಚಯಿತುಂ ಆಹ ಸರ್ವಸ್ಯೇತಿ. ಪೂರ್ವಮುಕ್ತಮಾಸೀತ್. ಷಟ್ಚತ್ವಾರಿಂಶತ್ತಮೇ ಶ್ಲೋಕೆ अस्मिन्नेव अध्याये द्वितीयेऽध्याये षट्चत्वारिंशत्तमे श्लोके किमुक्तमासीदिति चेत् अहं तदुभयं बिभ्रत् भ्रान्तिमात्मनि यच्छति इति. दृश्याः शब्दादयः क्लृप्ताः द्रष्टृ च ब्रह्म निर्गुणम्. दृश्याः शब्दादयः सन्ति. दृश्याः इत्युक्ते बाह्याः दृश्याः. अहङ्कारः अपि वस्तुतः दृश्यमेव, किन्तु अत्र दृश्यशब्देन अहङ्कारात् बाह्याः दृश्याः विवक्षिताः. दृश्याः शब्दादयः ते सर्वेपि क्लृप्ताः इत्युक्ते कल्पिताः, अध्यस्ताः सन्ति, न तु वास्तवाः. द्रष्टृ च ब्रह्म निर्गुणं. द्रष्टृ ब्रह्म चैतन्यस्वरूपं ब्रह्म वर्तते. तत्र द्रष्टृत्वमप्यध्यस्तम् इत्येतदग्रे विव्रियते. इदानीं द्रष्टृब्रह्म इत्येव चिन्त्यताम्. अहं तदुभयं बिभ्रत्. अहम् इत्युक्ते अहङ्कारः. तदुभयं बिभ्रत् इत्युक्ते दृश्याः दृश्यान् द्रष्टारञ्च बिभ्रत्. उभयोरपि सम्बन्धः अहङ्कारे भवति. एवं सत् आत्मनि भ्रान्तिं यच्छति. आत्मनि भ्रान्तिं यच्छति इत्युक्ते दृश्यं मत्सम्बद्धम् इति भ्रान्तिम् आत्मनि जनयति. वस्तुतः असम्बद्धमेव दृश्यं मयि सम्बद्धं वर्तते इति भ्रान्तिम् अहङ्कारः आत्मनि जनयति. अहं तदुभयं बिभ्रद्भ्रान्तिमात्मनि यच्छतीति पूर्वमुक्तमासीत्. तत् प्रपञ्चयितुम् आह. इदानीमत्र तस्यैव प्रपञ्चनं. कथम् अहङ्कारः आत्मनि ईदृशीं भ्रान्तिं जनयतीति. सर्वस्येति. आत्मनः कूटस्थनिर्विभागचैतन्यमात्रशरीरस्य. आत्मनः शरीरमित्युक्ते आत्मनः स्वरूपम् इत्यर्थः. आत्मनः स्वरूपं कीदृशं? कूटस्थनिर्विभागचैतन्यमात्रम्. तत्र चैतन्यस्य विशेषणद्वयं कूटस्थम् इति. कूटस्थम् इत्युक्ते अपरिणामि. निर्विभागम् इत्युक्ते तत्र विभागः नास्ति, भेदः नास्ति. तादृशं चैतन्यम् एव आत्मनः स्वरूपो भवति. द्वैतानर्थसम्बन्धहेतुः. तत्र कूटस्थनिर्विभागचैतन्यमात्रशरीरम् इत्यनेन आत्मनः दृश्यासम्बद्धत्वे हेतुरुक्तो भवति. आत्मा कुतः दृश्यसम्बद्धो न भवति इत्युक्ते आत्मनः स्वरूपम् इदं वर्तते. तस्मादात्मनः कदाचित् दृश्यसम्बन्धो न भवति. तथापि
ದ್ವೈತಾನರ್ಥಸಂಬಂಧಹೇತುಃ ತಥಾಪಿ ಅಸ್ಮಾಭಿರಾತ್ಮನಃ ದ್ವೈತಸಂಬಂಧಃ ಅನುಭೂಯತೆ ತತ್ರ ಕೋ ಹೇತುಃ ಇತಿ ಚೇತ್ ಅವಿದ್ಯಾನಿರ್ಮಿತಶರೀರಃ ಅಹಂಕಾರಃ ಏವ. ಅಹಂಕಾರಃ ಏವ ತತ್ರ ಹೇತುಃ. ಅಹಂಕಾರಃ ವಾಸ್ತವಂ ಸಂಬಂಧಂ ಜನಯತಿ ವಾ ಇತಿ ಚೇತ್ ನ. ಕುತಃ ಅಹಂಕಾರಃ ಅಪಿ ಕಲ್ಪಿತಃ ಏವ. ತದೇವೋಚ್ಯತೆ ಅವಿದ್ಯಾನಿರ್ಮಿತಶರೀರಃ ಅಹಂಕಾರಃ ಇತಿ. ಅಹಂಕಾರಸ್ಯ ಸ್ವರೂಪಂ ಅವಿದ್ಯಾನಿರ್ಮಿತಂ ವರ್ತತೆ, ವಾಸ್ತವಂ ನಾಸ್ತಿ. ತಸ್ಮಾತ್ ಅಹಂಕಾರಜನಿತಃ ಸಂಬಂಧೋಪಿ ವಾಸ್ತವೋ ನ ಭವಿತುಮರ್ಹತಿ. ತಸ್ಮಾತ್ ಆತ್ಮನಃ ಅನಾತ್ಮಭಿಃ ಸಹ ಯಃ ಸಂಬಂಧೋ ವರ್ತತೆ ಸ ಸಂಬಂಧೋಪಿ ಕಲ್ಪಿತ ಏವ ನ ವಾಸ್ತವಃ ಇತ್ಯೇತದವಗಂತವ್ಯಂ. ಕುತಃ ಕುತಃ ಅಹಂಕಾರಃ ಸಂಬಂಧಹೇತುರ್ಭವತಿ ಆತ್ಮನಃ ದ್ವೈತಸಂಬಂಧಹೇತುರ್ಭವತಿ. ತತ್ರ ಏವಃ ಇತ್ಯಸ್ಯ ಅಗ್ರೆ ವಿರಾಮಃ. ತತಃ ಪರಂ ಕುತಃ ಇತಿ ಪ್ರಶ್ನಃ. ತಸ್ಯೋತ್ತರಂ ತಸ್ಯಾಹಂಕಾರಸ್ಯ ದ್ವೈತೇನ ಅನರ್ಥೇನಾತ್ಮನಾ ಚ ಉಪರಕ್ತತ್ವೇನ ದ್ವೈತಸ್ಯ ಆತ್ಮನಿ ಪ್ರಾಪಕತ್ವಾದಿತ್ಯರ್ಥಃ. ತಸ್ಯ ಅಹಂಕಾರಸ್ಯ ದ್ವೈತೇನ ಅನರ್ಥೇನ ಆತ್ಮನಾ ಚ ಉಪರಕ್ತತ್ವೇನ ಅಯಂ ಅಹಂಕಾರಃ ದ್ವೈತೇನ ಅನರ್ಥೇನ ಉಪರಕ್ತೋ ವರ್ತತೆ. ಅನರ್ಥಃ ಅನರ್ಥೇನ ಇತಿ ದ್ವೈತೇನ ಇತ್ಯಸ್ಯ ವಿಶೇಷಣಂ. ದ್ವೈತಸ್ಯ ವಿಶೇಷಣಂ ಅನರ್ಥಃ ಇತಿ. ದ್ವೈತಂ ಅನರ್ಥಂ ಇತಿ. ದ್ವೈತಂ ಅನರ್ಥಂ ಭವತಿ ಇತ್ಯೇತತ್ ಸ್ಮರಣೀಯಂ. ತಸ್ಮಾದೇವ ದ್ವೈತೇನ ಅನರ್ಥೇನ ಆತ್ಮನಾ ಚ ಉಪರಕ್ತತ್ವೇನ ದ್ವೈತೇನ ಅನರ್ಥೇನ ಸಹಾಪಿ ಅಹಂಕಾರಸ್ಯ ಉಪರಾಗೋ ವರ್ತತೆ. ಉಪರಾಗಃ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ಸಂಬಂಧಃ. ಆತ್ಮನಾ ಸಹ ಅಪಿ ತಸ್ಯ ಸಂಬಂಧೋ ವರ್ತತೆ, ಉಪರಕ್ತತ್ವಂ ವರ್ತತೆ. ಏವಂ ದ್ವೈತಸ್ಯ ಆತ್ಮನಿ ಪ್ರಾಪಕತ್ವಾತ್. ತಸ್ಮಾದೇವ ಆತ್ಮನಿ ದ್ವೈತಂ ಪ್ರಾಪಯತಿ ಅಹಂಕಾರಃ. ಅಹಂಕಾರಃ ಆತ್ಮನಿ ದ್ವೈತಂ ಪ್ರಾಪಯತಿ, ದ್ವೈತ ಸಂಬಂಧಂ ಜನಯತಿ ಇತ್ಯರ್ಥಃ. ನನು ಅಹಂಕಾರ ವ್ಯತಿರೇಕೇಣ ಏವ ಆತ್ಮನಃ ಸರ್ವೈರಪಿ ಸಂಬಂಧ ಸಂಭವಾತ್ ಅನರ್ಥ ಸ್ಯಾತ್ ಇತ್ಯಾಶಂಕ್ಯ. ಜಾನಾಮಿ ಅನುಭವಾಮಿ ಇತಿ ಅನರ್ಥರೂಪ ಸಂಬಂಧಃ ಕಾಲತ್ರಯೇ ಅಪಿ ಅಹಂಕಾರ ವ್ಯತಿರಿಕ್ತಾಧಿಷ್ಠಾನ ಚೈತನ್ಯೇನ ಸಂಭವತಿ ಇತ್ಯಾಹ. ತತ್ರ ಕಶ್ಚನ ಚೋದಯತಿ. ನನು ಅಹಂಕಾರ ವ್ಯತಿರೇಕೇಣ ಏವ, ಅಹಂಕಾರಂ ವಿನಾ ಏವ ಆತ್ಮನಃ ಸರ್ವೈರಪಿ ಸಂಬಂಧ ಸಂಭವಾತ್. ಮಧ್ಯೆ ಅಂತರ್ಗಡುನಾ ಕಿಂ ಅಹಂಕಾರೇಣ, ಮಧ್ಯವರ್ತಿನಾ ಅಹಂಕಾರೇಣ ಕಿಂ ಪ್ರಯೋಜನಂ ಇತಿ ಸಹ ಪೃಚ್ಛತಿ. ಅಹಂಕಾರಂ ವಿನಾ ಏವ ದ್ವೈತೇನ ಸಹ ಆತ್ಮನಃ ಸಂಬಂಧಃ ಸ್ಯಾದೇವ. ಅಹಂಕಾರ ವ್ಯತಿರೇಕೇಣೈವ ಆತ್ಮನಃ ಸರ್ವೈರಪಿ ಸಂಬಂಧ ಸಂಭವಾತ್ ಅನರ್ಥಃ ಸ್ಯಾತ್. ತಸ್ಮಾತ್ ಅಹಂಕಾರಂ ವಿನಾಪಿ ಅನರ್ಥಃ ಸಂಭವತಿ, ಆತ್ಮನಃ ಅನರ್ಥ ಸಂಬಂಧಃ ಸಂಭವತಿ
ಇತ್ಯಾಶಂಕ್ಯ ತಸ್ಯ ಉತ್ತರಂ ಜಾನಾಮಿ ಅನುಭವಾಮಿ ಇತಿ ಅನರ್ಥರೂಪಸಂಬಂಧಃ ಅಸ್ಮಾಭಿಃ ಅನರ್ಥರೂಪಸಂಬಂಧಃ ಕಥಮನುಭೂಯತೆ ಅನರ್ಥೇನ ಸಹ ಅಸ್ಮಾಕಂ ಸಂಬಂಧಃ ಕಥಮನುಭೂಯತೆ ಇತಿ ಚೇತ್ ಜಾನಾಮಿ ಅಹಮಿದಂ ಜಾನಾಮಿ ಇದಂ ಅನುಭವಾಮಿ ದುಃಖಂ ಅನುಭವಾಮಿ ಕಸ್ಯಚಿತ್ ಮರಣವಾರ್ತಾಂ ಜಾನಾಮಿ ತಜ್ಜನ್ಯಂ ದುಃಖಂಚ ಅನುಭವಾಮಿ ಇತ್ಯೇವಂ ಅಸ್ಮಾಕಂ ಅನರ್ಥೇನ ಸಹ ಸಂಬಂಧೋ ಭವತಿ. ಈದೃಶಃ ಸಂಬಂಧಃ ಕಾಲತ್ರಯೇ ಅಪಿ ಅಹಂಕಾರ ವ್ಯತಿರಿಕ್ತಾಧಿಷ್ಠಾನ ಚೈತನ್ಯೇನ ಸಂಭವತಿ. ಅಹಂಕಾರ ವ್ಯತಿರಿಕ್ತೆ ಅಹಂಕಾರ ಅನುಪಹಿತೆ ಅಧಿಷ್ಠಾನ ಚೈತನ್ಯೆ ಇತ್ಯುಕ್ತೆ ಶುದ್ಧ ಚೈತನ್ಯೆ ಕಾಲತ್ರಯೇ ಅಪಿ ಈದೃಶಃ ಸಂಬಂಧಃ ನ ಸಂಭವತಿ ಇತ್ಯಾಹ ನ ತು ಪರಮಾರ್ಥತಃ ಇತಿ ತದೇವೋಕ್ತಂ ಮೂಲೆ ನ ತು ಪರಮಾರ್ಥತಃ ಆತ್ಮನಃ ಅವಿದ್ಯಯಾ ತತ್ಕಾರ್ಯೇಣ ವಾ ಸಂಬಂಧಃ ಅಭೂತ್ ಅಸ್ತಿ ಭವಿಷ್ಯತಿ ವಾ ಅಭೂತ್ ಅಸ್ತಿ ಭವಿಷ್ಯತಿ ವಾ ಇತಿ ಕಾಲತ್ರಯೇ ಅಪಿ ಆತ್ಮನಃ ಅನಾತ್ಮಭಿಃ ಸಹ ಸಂಬಂಧಃ ನಿರಸ್ಯತೆ. ತಸ್ಯ ಕುತಃ ಸಂಬಂಧೋ ನ ಭವತಿ ತಸ್ಯ ಅಪರಿಲುಪ್ತದೃಷ್ಟಿಸ್ವಾಭಾವ್ಯಾದಿತಿ. ತಸ್ಯ ಕೂಟಸ್ಥ ಚೈತನ್ಯಸ್ವರೂಪತ್ವಮೇವ ತತ್ರ ಹೇತುಃ ಸಂಬಂಧಾಭಾವೇ ಹೇತುಃ. ಇದಾನೀಂ ಶ್ಲೋಕಃ ವ್ಯಾಖ್ಯಾಯತೆ. ದೃಶ್ಯಾನುರಕ್ತಮಿತಿ ದೃಶ್ಯೈ ಶಬ್ದಾದಿಭಿರನುರಕ್ತಂ ಸಂಬದ್ಧಂ. ದೃಶ್ಯಾನುರಕ್ತಂ ಇತ್ಯುಕ್ತೆ ದೃಶ್ಯೈಃ ದೃಶ್ಯಾಃ ಕೆ ಶಬ್ದಾದಯಃ ಶಬ್ದಸ್ಪರ್ಶರೂಪರಸಗಂಧಾಃ ಇತ್ಯೇವಂ ದೃಶ್ಯಾಃ ಸಂತಿ. ತೈಃ ದೃಶ್ಯಾದಿಭಿಃ ಅನುರಕ್ತಂ ಇತ್ಯುಕ್ತೆ ಸಂಬದ್ಧಂ. ಅಂತಃಕರಣು ಅತ್ರ ತದ್ ಇತಿ ಮೂಲೆ ವರ್ತತೆ. ತದ್ ಇತ್ಯಸ್ಯಾರ್ಥಃ ಅಂತಃಕರಣಂ ಇತಿ. ಸ್ವಾತ್ಮನಿ ಪ್ರತಿಬಿಂಬಿತ ಚೈತನ್ಯಾಭಾಸಾತ್ ತೇಷಾಂ ದ್ರಷ್ಟೃಭವತಿ. ದೃಶ್ಯಾನುರಕ್ತಂ ತದ್ದ್ರಷ್ಟೃಭವತಿ. ದ್ರಷ್ಟೃ ಕಥಂ ಭವತಿ ಇತ್ಯುಕ್ತೆ ತತ್ರ ಅಹಂಕಾರಃ ಸ್ವಯಮೇವ ದ್ರಷ್ಟೃ ನ ಭವತಿ ದ್ರಷ್ಟಾ ನ ಭವತಿ. ಕುತಃ ತಸ್ಯ ಜಡಸ್ವರೂಪತ್ವಾತ್ ಜಡಸ್ವಭಾವತ್ವಾತ್. ಅಹಂಕಾರಃ ಸ್ವತಃ ಜಡರೂಪ ಏವ ಭವತಿ. ತಸ್ಮಾತ್ ಸ್ವತಃ ಏವ ಅಹಂಕಾರಸ್ಯ ದ್ರಷ್ಟೃತ್ವಂ ನ ಸಂಭವತಿ. ಕಿಂತು ಸ್ವಾತ್ಮನಿ ಪ್ರತಿಬಿಂಬಿತ ಚೈತನ್ಯಾಭಾಸಾತ್ ತೇಷಾಂ ದ್ರಷ್ಟೃಭವತಿ. ಅಹಂಕಾರೆ ಚೈತನ್ಯಸ್ಯ ಪ್ರತಿಬಿಂಬೋ ವರ್ತತೆ, ಚಿದಾಭಾಸೋ ವರ್ತತೆ. ಚೈತನ್ಯಾಭಾಸವಶಾತ್ ಅಹಂಕಾರಃ ಇತರೇಷಾಂ ದೃಶ್ಯಾನಾಂ ದ್ರಷ್ಟೃಭವತಿ ದ್ರಷ್ಟಾ ಭವತಿ. ಇತ್ಯುಕ್ತೆ ಇತರ ದೃಶ್ಯಾಪೇಕ್ಷೆಯ ಶಬ್ದಾದ್ಯಪೇಕ್ಷೆಯ ಅಹಂಕಾರಃ ದ್ರಷ್ಟಾ ಭವತಿ. ಕಥಂ ಚಿದಾಭಾಸ ಸಾಹಾಯ್ಯೇನ ಪ್ರತಿಬಿಂಬಿತ ಚೈತನ್ಯೇನ ದ್ರಷ್ಟಾ ಭವತಿ. ಏವಂ ಅಹಂಕಾರಸ್ಯ
दृश्यैः सह सम्बन्धः एव मुक्तो भवति। इतरेषां दृश्यानाम् अहङ्कारः द्रष्टृभवति इति। ಅಂತಃಕರಣಂ ದ್ರಷ್ಟೃಭವತಿ। ಅಂತಃಕರಣಮಿತ್ಯುಕ್ತೆ ಅಹಂಕಾರಃ ಏವ ವಿವಕ್ಷಿತಃ। ಅಹಂಕಾರಃ ದ್ರಷ್ಟಾ ಭವತಿ। ಅಂತಃಕರಣಂ ಇತಿ ನಪುಂಸಕಂ ತಸ್ಮಾತ್ ದ್ರಷ್ಟೃ ಇತ್ಯುಕ್ತಂ ವರ್ತತೆ ನಪುಂಸಕಪ್ರಯೋಗಃ। ತದೇವ ಚ ದ್ರಷ್ಟ್ರಾತ್ಮಚೈತನ್ಯಾನುರಂಜಿತಂ ಭವತಿ ಇತ್ಯಸ್ಮಾದೂರ್ಧ್ವಂ ಇತ್ಯಸ್ಮಾತ್ ಪರಃ ವಿರಾಮಃ ಅಪೇಕ್ಷಿತಃ, ದಂಡಃ ಅಪೇಕ್ಷಿತಃ। ತದೇವ ಚ ದ್ರಷ್ಟ್ರಾತ್ಮಚೈತನ್ಯಾನುರಂಜಿತಂ ಇದಾನೀಂ ತಸ್ಯೈವ ಅಂತಃಕರಣಸ್ಯ ದ್ರಷ್ಟ್ರಾ ಸಹ ಇತ್ಯುಕ್ತೆ ಆತ್ಮನಾ ಸಹ कीदृशः सम्बन्धो भवति इत्येतदुच्यते। तदेव च द्रष्टृ तत्र द्रष्टनुरञ्जितम् इत्यस्ति खलु। दृश्यं द्रष्टनुरञ्जितम् इत्यस्ति, तदेव व्याख्यायते। तदेव च द्रष्ट्रात्मचैतन्यानुरञ्जितं यदा तदेव अंतःकरणं द्रष्टृभूतेन आत्मना सह इत्युक्ते वास्तवेन द्रष्टृ इत्यनेन अत्र चैतन्यं विवक्षितं। द्रष्टृ आत्मचैतन्यानुरञ्जितं सत् यदा अयम् अहङ्कारः अथवा इदम् अन्तःकरणम् आत्मचैतन्येन अनुरञ्जितं भवति सत् तस्य चैतन्यस्य दृश्यम् अवभास्यम् इव भवति। तस्य चैतन्यस्य दृश्यम् इव भवति। दृश्यम् इत्युक्ते अवभास्यं प्रकाश्यम् इव भवति। इव भवति इत्युक्ते वस्तुतः तथा न भवति। वस्तुतः अहङ्कारस्य मिथ्यात्वात् वस्तुतः तस्य दृश्यत्वमपि नास्ति इत्यभिप्रायः। अवभास्यम् इव भवति विरामः। तदेवम् उक्तन्यायेन अहं वृत्त्या उभयम् अपि द्रष्टृदृश्यञ्च इत्येतत् अनुरक्तम्। एवम् उक्तन्यायेन उक्तया रीत्या अहं वृत्त्या उभयम् अपि अनुरक्तं भवति। अंतःकरणम् उभाभ्याम् अनुरक्तं, तस्मात् तत्र जायमाना अहं वृत्तिरपि उभयानुरञ्जितं भवति। सा वृत्तिः अहम् इति वृत्तिः, अहम् इति प्रत्ययः, अहं वृत्तिः अहं प्रत्ययः इत्युच्यते। अंतःकरणे उदीयमाना अहं वृत्तिः, अहम् अयमस्मि, अहं जानामि, अहं तिष्ठामि इत्येवं या अहं वृत्तिरुदेति सा अहं वृत्तिः उभयम् अपि उभयानुरक्तं भवति। इत्युक्ते उभयमपि विषयीकरोति इत्यभिप्रायः। वस्तुतः अहं वृत्तिः अंतःकरणाश्रिता वर्तते। अंतःकरणम् एव तस्य आश्रयः, तस्याः आश्रयः अहं वृत्तेः। तत्र अनयोरुभयोरपि वर्तमानत्वात्, सम्बद्धत्वेन वर्तमानत्वात् उभये अपि तद्विषयीकरोति। तस्मादेव वदामः अहम् इदं जानामि इति। अहम् इदं जानामि, तत्र किं भवति? अहम् इति आत्मा अपि अहं वृत्त्या अहं वृत्तौ भाति, आत्मा अपि अहम् इति।
इदम् इति तत्र इदम् इति विषयोऽपि भाति, इदं शब्दादिकम् इति विषयोऽपि भाति। एवम् अहं वृत्त्या उभयम् अपि अनुरक्तं वर्तते। कथम् अहमिदं जानामीति, अहमिदं जानामीत्यत्र आत्मा अत्र वस्तुतः पदार्थत्रयं भाति। एतस्यां वृत्तौ अहङ्कारः आत्मा, तद्विशिष्टः आत्मा, अहङ्कारविशिष्टः आत्मा, अपि च विषयः अपि, इदम् इति विषयः अपि भाति। एवम् अहङ्कारेण आत्मानात्मनोः सम्बन्धः क्रियते। तेन अत्यन्तविविक्तयोः द्रष्टृदृश्ययोः सम्बन्धहेतुरहङ्कारः एव। एवं द्रष्टृदृश्ययोः आत्मानात्मनोः वस्तुतः अत्यन्तविविक्तयोः एतौ आत्मानात्मानौ अत्यन्तविविक्तौ स्तः। उभयोरपि कदाचित् सम्बन्धः वस्तुगत्या न भवत्येव, तथापि तयोः सम्बन्धहेतुरयम् अहङ्कारः एव। अहङ्कारः उभयोः सम्बन्धं जनयति इति तन्निवृत्तौ आत्मनः अद्वैतत्वं युक्तम्। एवम् अहङ्कारनिवृत्तौ आत्मनः अद्वैतत्वं युक्तम् इत्यर्थः। अग्रिमस्य श्लोकस्य सम्बन्धः इह केचित् चोदयन्ति। इह केचित् चोदयन्ति योऽयम् अन्वयव्यतिरेकाभ्याम् अन्वयव्यतिरेकाभ्याम् अनात्मतया उत्सारितः अहङ्कारः वाक्यार्थप्रतिपत्तये सोऽयं विपरीतार्थः संवृत्तः। यस्मात् अहं ब्रह्मास्मि इति ब्रह्माहं पदार्थयोः सामानाधिकरण्यश्रवणात् अनात्मार्थेन सामानाधिकरण्यं प्राप्नोति। वक्तव्या वा प्रत्यगात्मनि तस्य वृत्तिरिति सोच्यते प्रसिद्धलक्षणा गुणवृत्तिभिः। इह केचित् चोदयन्ति, केचित् वादिनः अहङ्कारम् अधिकृत्य इदं चोद्यमुत्थापयन्ति। किं चोद्यं? योऽयम् अन्वयव्यतिरेकाभ्याम् अनात्मतया उत्सारितः अहङ्कारः। अत्र एतावत्पर्यन्तं किं कृतमस्माभिरिति चेत् अन्वयव्यतिरेकाभ्याम् अहङ्कारः आत्मनः पृथक्कृतो भवति, विविक्तो भवति। अहङ्कारः अनात्मा इत्येतद् अन्वयव्यतिरेकाभ्याम् एतावत्पर्यन्तं प्रदर्शितम्। योऽयम् अन्वयव्यतिरेकाभ्याम्, अन्वयव्यतिरेकौ प्रदर्शितौ स्तः। यथा सुषुप्तौ आत्मनः सत्त्वेपि जाग्रति आत्मनः सत्त्वे अहङ्कारसत्त्वम्,
आत्मा अस्ति, अहंकारः अस्ति। सुषुप्तौ आत्मा अनुवर्तते किंतु अहंकारः नानुवर्तते, तस्मात् अहंकारः अनात्मा इति। एवं अहंकारः अनात्मतया उत्सारितो भवति, अनात्मतया निषिद्धो भवति। तस्य अनात्मत्वं प्रदर्श्य तस्य आत्मत्वं वा आत्मधर्मत्वं वा निषिद्धं भवति। तदेव उत्सारितः इत्यनेन विवक्षितम्। उत्सारितः इत्युक्ते दूरीकृतः, दूरीकृतः इत्युक्ते अनात्मत्वेन निश्चितः इत्यभिप्रायः। कुतः एतत् सर्वं कृतमस्माभिः? एवं अहंकारात्मनोः विवेकस्य प्रयोजनं किम् इति चेत् वाक्यार्थप्रतिपत्तये। तत्त्वमसि अहं ब्रह्मास्मि इति महावाक्यस्य अहं ब्रह्मास्मि इत्यादेः महावाक्यस्य अर्थप्रतिपत्त्यर्थम् अयं विवेकः अस्माभिः क्रियते। इत्युक्ते त्वं पदार्थविवेकाय इदानीं त्वं पदार्थविवेकः अस्माभिः क्रियमाणो वर्तते। ईदृशः विवेकः कृते विवेके, ईदृशे विवेके कृते एव वाक्यार्थः सम्यक् बोद्धुं शक्यः। किन्तु पूर्वपक्षी ब्रूते वाक्यार्थज्ञानार्थम् आत्मनः अहंकारस्य च विवेकः कृतः, अहंकारः अनात्मा इत्यपि साधितः। किन्तु यदिदानीं भवता साधितं तत् भवतः एव अनिष्टं जनयति इति पूर्वपक्षी ब्रूते। तत् किमिति चेत् वाक्यस्य कः अर्थः भवता इष्टः? तत्त्वमसि इत्यस्य वा अहं ब्रह्मास्मि इत्यस्य वा वाक्यस्य कीदृशः अर्थः भवता इष्टः इति चेत् आत्मब्रह्मणोः ऐक्यार्थः एव। आत्मनः ब्रह्मणा सह अभेदः, अभेदरूपो वाक्यार्थः ऐक्यरूपं वाक्यार्थम्, ऐक्यरूपो वाक्यार्थः भवदिष्टः। किन्तु इदानीं किं भवति इति चेत् अहम् इत्येतत्, अहम् इत्यस्य अर्थः कः? अहंकारः खलु। अहम् इति तु अहंकारः उच्यते। कुतः? अहम् इति प्रत्ययो यः वर्तते सः प्रत्ययः तस्य विषयः कः भवति? तस्य विषयः अहंकारः एव भवति। इत्युक्ते अहमिति प्रत्ययः स्वाश्रयं विषयीकरोति। इदमिति प्रत्ययः, इदं प्रत्ययस्तु स्वाश्रयव्यतिरिक्तं विषयीकुर्यात्। किन्तु अहमिति प्रत्ययस्तु स्वस्य आश्रयमेव विषयीकरोति। इत्युक्ते यः अहम् इति वदति तमेव सः प्रत्ययः विषयीकरोति खलु। यदि अहम् अहमिति वदामि तर्हि तस्य अहम् इत्यस्य प्रत्ययस्य विषयः कः? अहमेव भवामि। इदानीम् अहम् इति यः प्रत्ययो वर्तते तस्य आश्रयः अहंकारः, अंतःकरणम् इत्येतद् भवदिष्टम्। तत्तु सम्यक्। तस्मात् अहम् इति शब्दस्यापि अर्थः अहंकारः एव भवति।
अहम् इति शब्दस्य विषयः अहम् इति अर्थस्य विषयश्च अहङ्कारः एव भवति। तादृशः अहङ्कारः अनात्मा इत्येतद् भवता इदं साधितम्। एवं चेत् श्रुतौ अस्माभिः किं दृश्यते? श्रुत्या किमुच्यते? अहं ब्रह्मास्मि इति अहम् इत्यस्य ब्रह्मा इत्यनेन सामानाधिकरण्यं वर्तते। श्रुतौ अहम् इत्यस्य अहमित्यस्य शब्दस्य ब्रह्म इत्यनेन शब्देन सह पदेन सह सामानाधिकरण्यं दृश्यते। एवं चेत् तत्र वाक्यार्थः कः जातः? ब्रह्म अहङ्कारः इति खलु। अहमित्यस्य अर्थः अहङ्कारः, ब्रह्म इत्यस्य ब्रह्म अर्थः। अनयोः सामानाधिकरण्यं श्रूयते इति चेत् अहम् इत्येतत् अनात्मा, तस्य अनात्मनः अहम् इत्यस्य ब्रह्म इत्यनेन सामानाधिकरण्यं वर्तते। इत्युक्ते ब्रह्म अनात्मा इत्यर्थः सिद्धो भवति। अवगम्यते खलु? तस्मात् सोऽयं विपरीतार्थः संवृत्तः। यः अहङ्कारस्य यदनात्मत्वं भवता साधितं तस्य फलं किं भवति इति चेत् महावाक्यस्य त्वदिष्टः अर्थः न भवति, किन्तु त्वदिष्टविपरीतार्थ एव प्रसज्यते। स विपरीतार्थः कः इति चेत् ब्रह्म अनात्मा इति। ब्रह्म अहङ्कारः, ब्रह्म अनात्मा इति विपरीतार्थः संवृत्तः। तस्मात् यद्भवता साधितं तेन भवतः इष्टं किञ्चिन्न जातं, किन्तु भवतः अनिष्टमेव प्रसक्तं वर्तते इति। तदेवोच्यते, विव्रियते। यस्मात् कुतः अनिष्टं विपरीतार्थो जातः इति चेत् यस्मात् अहं ब्रह्मास्मि इति। अहं ब्रह्मास्मि इति यद् महावाक्यं वर्तते तत्र ब्रह्म अहं पदार्थयोः सामानाधिकरण्यश्रवणात् तत्र ब्रह्म अहम् अनयोः पदयोः सामानाधिकरण्यं दृश्यते। तस्मात् अनात्मार्थेन सामानाधिकरण्यं प्राप्नोति। ब्रह्मणः अनात्मार्थेन इत्युक्ते अनात्मना सह अनात्मार्थकेन अहम् इत्यनेन ब्रह्मणः सामानाधिकरण्यं प्राप्नोति। तस्मात् अहङ्कारः ब्रह्म अनात्मा ब्रह्म इति अस्य वाक्यस्य अर्थः प्रसज्यते। यदि अस्य परिहारः भवता करणीयः तर्हि भवता किं वक्तव्यं स्यात्? भवता वक्तव्यं स्यात्, भवता इत्युक्ते पूर्वपक्षिणा वक्तव्यं भवेत्, अत्र अहं शब्दः न अहङ्कारार्थकः। अहं शब्दस्य अर्थः अत्र अहङ्कारार्थो न भवति, किन्तु अहं शब्दस्य अर्थः आत्मा एव। तस्मात् अस्मदिष्टः अर्थः सिद्ध्यति इति भवता वक्तव्यं भवति, सिद्धान्तिना वक्तव्यं भवति इति पूर्वपक्षी ब्रूते। किन्तु तत्तु न भवति इति पूर्वपक्षिणः अभिप्रायः।
वक्तव्या वा प्रत्यगात्मनि तस्य वृत्तिरिति। यदि अस्य परिहारः भवता इष्यते तर्हि प्रत्यगात्मनि तस्य तस्य इत्युक्ते अहं शब्दस्य अहम् इत्यस्य पदस्य प्रत्यगात्मनि वृत्तिः प्रत्यगात्मनि तस्य वृत्तिः इत्युक्ते प्रत्यगात्म अर्थबोधकत्वम् अहम् इत्यस्य पदस्य वक्तव्या भवति भवता वक्तव्या भवति, अन्यथा भवदिष्टः अर्थः न सिद्ध्यति इति। यदि अहम् इत्यस्य अर्थस्य अहङ्कारः तर्हि पूर्वमुक्तेन न्यायेन त्वदिष्टः अर्थः न सिद्ध्यति। तस्मात् अहम् इत्यस्य पदस्य प्रत्यगात्मनि वृत्तिः भवता वक्तव्यं भवति वक्तव्या भवति। प्रत्यगात्मनि वृत्तिः इत्युक्ते प्रत्यगात्म अर्थेन सह अहम् इत्यस्य पदस्य यः सम्बन्धो वर्तते पदपदार्थसम्बन्धः एव वृत्तिः इत्युच्यते। अत्र वृत्तिः इत्यनेन ಅಂತಃಕರಣವೃತ್ತಿರ್ನ ವಿವಕ್ಷಿತ। ಕಸ್ಮಿಂಶ್ಚಿದರ್ಥೆ ಶಬ್ದಸ್ಯ ಯಃ ಸಂಬಂಧೋ ವರ್ತತೆ ತಾದೃಶಸ್ಯ ಅರ್ಥಸ್ಯ ಬೋಧಕತ್ವರೂಪಃ ಯಃ ಸಂಬಂಧೋ ವರ್ತತೆ ಸ ಏವ ವೃತ್ತಿಃ ಇತ್ಯುಚ್ಯತೆ। ತತ್ರ ಪ್ರಾಯಃ ಶಾಸ್ತ್ರೇಷು ವೃತ್ತಿತ್ರಯಂ ವರ್ತತೆ। ಮುಖ್ಯಾವೃತ್ತಿಃ ಅಥವಾ ಅಭಿಧಾವೃತ್ತಿಃ ಇತಿ ಕಾಚನ ವೃತ್ತಿಃ। ಮುಖ್ಯಾವೃತ್ತಿಃ ಅಥವಾ ಅಭಿಧಾವೃತ್ತಿಃ ಇತಿ। ಅಭಿಧಾವೃತ್ಯ ಕಸ್ಯಚಿತ್ ಶಬ್ದಸ್ಯ ವಾಚ್ಯಾರ್ಥಃ ಸಿದ್ಧ್ಯತಿ। ಯಥಾ ಗಂಗಾ ಇತ್ಯಸ್ಯ ವಾಚ್ಯಾರ್ಥಃ ಜಲಪ್ರವಾಹಃ ಜಲಂ ಜಲೇನ ಅರ್ಥೇನ ಸಹ ಗಂಗಾ ಇತ್ಯಸ್ಯ ಯಃ ಸಂಬಂಧೋ ವರ್ತತೆ ಸ ತು ಸಾಕ್ಷಾತ್ ಸಂಬಂಧಃ ಕುತಃ ಸಾಕ್ಷಾದೇವ ತಮರ್ಥಂ ಬೋಧಯತಿ। ತಸ್ಮಾತ್ ಸಾ ವೃತ್ತಿಃ ಅಭಿಧಾವೃತ್ತಿಃ ಅಥವಾ ಮುಖ್ಯಾವೃತ್ತಿಃ ಅಥವಾ ಪ್ರಸಿದ್ಧಾವೃತ್ತಿಃ ಇತ್ಯಪಿ ಕ್ವಚಿದುಚ್ಯತೆ। ಅತ್ರ ತು ಪ್ರಸಿದ್ಧಾವೃತ್ತಿಃ ಇತ್ಯುಕ್ತೋ ವರ್ತತೆ। ದ್ವಿತೀಯಾವೃತ್ತಿಃ ದ್ವಿತೀಯ ಲಕ್ಷಣಾವೃತ್ತಿಃ ಇತಿ ಲಕ್ಷಣ ಇತ್ಯುಚ್ಯತೆ। ಲಕ್ಷಣ ಇತ್ಯುಕ್ತೆ ಶಕ್ಯಸಂಬಂಧೋ ಲಕ್ಷಣ ಇತ್ಯುಚ್ಯತೆ। ಯದಿ ಶಬ್ದಸ್ಯ ಅರ್ಥೇನ ಸಹ ಸಂಬಂಧಃ ಸಾಕ್ಷಾನ್ನ ಭವತಿ ಕಿಂತು ಶಬ್ದಸ್ಯ ಯಃ ವಾಚ್ಯಾರ್ಥಃ ತೇನ ಸಂಬದ್ಧೇನ ಕೇನಚಿದರ್ಥೇನ ಸಹ ಶಬ್ದಸ್ಯ ಸಂಬಂಧೋ ಭವತಿ ತಾದೃಶ ಸಂಬಂಧಃ ಲಕ್ಷಣ ಇತ್ಯುಚ್ಯತೆ। ಯದಾ ಕಶ್ಚನ ಶಬ್ದಃ ಸ್ವವಾಚ್ಯಾರ್ಥಸಂಬದ್ಧಂ ಕಂಚಿದರ್ಥಂ ಬೋಧಯತಿ ತದಾ ಲಕ್ಷಣ ಇತ್ಯುಚ್ಯತೆ। ಯಥಾ ಗಂಗಾ ಇತ್ಯಸ್ಯ ಗಂಗಾತೀರೆ ಲಕ್ಷಣ ಗಂಗಾ ಇತಿ ಶಬ್ದಃ ಗಂಗಾತೀರಂ ಬೋಧಯತಿ ಕಥಂ ನ ತು ಸಾಕ್ಷಾತ್ ಕಿಂತು ಗಂಗಾ ಇತ್ಯಸ್ಯ ಶಬ್ದಸ್ಯ ವಾಚ್ಯಾರ್ಥಃ ಜಲಪ್ರವಾಹಃ ತಜ್ಜಲಸಂಬದ್ಧ ತೀರೋ ವರ್ತತೆ। ಏವಂ ವಾಚ್ಯಾರ್ಥಸಂಬದ್ಧಃ
यः अर्थो वर्तते तेन सह केनचित् कस्यचित् शब्दस्य बोधकत्वेन यः सम्बन्धो वर्तते सः लक्षणा इत्युच्यते इति लक्षणावृत्तिः द्वितीया वृत्तिर्भवति। तृतीया गुणवृत्तिः गौणीवृत्तिः इत्यप्युच्यते। गौणीवृत्तिः इत्युक्ते यथा सिंहो माणवकः इति। सिंहो माणवकः कश्चन माणवको वर्तते, बालः वर्तते, वटुर्वर्तते। सः वटुः केनचिदुच्यते, तद्विषये केनचिदुच्यते अयं सिंहः इति। वस्तुतः सः सिंहो नास्ति। वस्तुतः तस्य सिंहत्वं नास्ति, तथापि सः सिंहः इत्युच्यते। कुतः? सिंहगुणवत्वात्। सिंहस्य कश्चित् धर्मः तस्मिन् वर्तते, तस्मिन् अयं सिंहः इति उपचारेण उच्यते। ईदृशी वृत्तिः गौणीवृत्तिः इत्यभिधीयते। गौणीवृत्तिरेव उपचारः इति शास्त्रेषु व्यवह्रियते। एवम् अत्र सिद्धान्ती ब्रूते अहम् इति यद्यपि सामान्यतः अहङ्कारमेव बोधयति, तथापि परिशील्यमाने सति अहम् इति शब्दः, अहमिति पदं त्रिभिरपि वृत्तिभिः, मुख्यया वृत्त्या, लक्षणया वृत्त्या, गौण्या च वृत्त्या अहङ्कारः आत्मानं बोधयितुं समर्थः। अहङ्कारः न, अहम् इति पदं आत्मानं बोधयितुं समर्थं भवति इत्येतत् प्रदर्श्यते। अत्र एकेन श्लोकेन लक्षणा प्रदर्श्यते। लक्षणया कथम् अहम् इति पदम् आत्मानं बोधयति इति। अपरेण प्रसिद्धा वृत्तिः न, प्रसिद्धा न, गौणीवृत्तिः प्रदर्श्यते। गौण्यावृत्त्या कथम् अहम् इति पदम् आत्मानं बोधयति इति तृतीयेन, इत्युक्ते षट्पञ्चाशत्तमेन श्लोकेन मुख्या वृत्तिः प्रदर्श्यते। कथं मुख्यया वृत्त्यापि अहम् इति आत्मानं बोधयति इति। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।